तस्य प्रयोगः संभाषणे कथं करणीयः इति दृष्टम्। प्रथमा विभक्ति कर्ता अर्थे प्रयुज्यते। रामः गच्छति। गमनक्रियायाः कर्ता रामः अस्ति, अतः रामः प्रथमा। सीता रामं पश्यति। अत्र सीता दर्शनक्रियायाः कर्ता कर्त्री अस्ति, अतः सीता प्रथमा। किन्तु अत्र रामं, सीता रामं पश्यति, रामं द्वितीया विभक्ति। किमर्थं द्वितीया? कर्तुः ईप्सिततमं कर्म, कर्त्याचा आवडता विषय, वस्तु, व्यक्ति, ठिकाण, तत्र द्वितीया विभक्ति भवति। तृतीया विभक्ति साधनार्थे, करणार्थे, यत्र क्रिया साधयितुं करणस्य आवश्यकता अस्ति, तस्मिन् करणे तृतीया विभक्ति भवति। अहं नेत्राभ्यां पश्यामि। दर्शनक्रियायाः कृते नेत्रे साधनं स्तः। नेत्रद्वयं साधनम् अस्ति, अतः तृतीया। चतुर्थी विभक्ति दानार्थे, यत्र दानं भवति तत्र चतुर्थी विभक्ति भवति। यः दानं स्वीकरोति, यः लाभार्थी अस्ति, तस्य चतुर्थी विभक्ति भवति। पंचमी विभक्ति यत्र सेपरेशन, अपादानं भवति, वस्तु एका वस्तु अन्या वस्तु तेषां भिन्नीकरणं भवति, विलगीकरणं भवति, तत्र पंचमी विभक्ति भवति। षष्ठी विभक्ति कुत्र भवति? यत्र यत्र वस्तुद्वयोः मध्ये संबंधः वर्तते, तत् संबंधं दर्शनार्थं षष्ठी विभक्ति भवति। मम गीता, मम गीता, पुस्तकस्य मम संबंधः अस्ति, अतः मम षष्ठी विभक्ति अभवत्। यत्र यत्र संबंधः भवति तत्र तत्र षष्ठी विभक्ति अस्ति। इदानीं षष्ठी विभक्तेः इतोपि कः प्रयोगः भविष्यति तत्सर्वं पश्यामः। एकम् उत्तमं गीतमपि संस्कृतभाषायां वर्तते, यत् षष्ठी विभक्तेः बोधनं करोति, षष्ठी विभक्तिं बोधयति, तदपि पश्यामः। अनन्तरम् अष्टमे अध्याये एकः उत्तमः श्लोकः अस्ति, तं श्लोकमपि सावधानमनसा द्रक्ष्यामः। इदानीं विलम्बं न कृत्वा शीघ्रम् आरम्भं करोमि। पश्यतु षष्ठी विभक्तेः अन्यः प्रयोगः। किम् अभवत् अहं न जानामि।
वयमपि न जानामि. जाणीमः. काय झालं? कुठपासून अडकलं? तुम्ही बोलला ते बघूया आपण आणि नंतर. एकच मिनिट झाला? हो हो एकच मिनिट ना, एवढं जे हो मध्ये हो सगळं प्रथमाषष्ठी कुत्र कुत्र भवती हो, ते सर्व झालं, ते व्यवस्थित झालं. आम कथम भवती अहं न जानामि. अस्तु. आम पश्यन्तु. हा. षष्ठी विभक्ति ही रामः रामस्य रामः रामस्य पुत्रः वदन्तु पुत्रस्य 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 विद्यालयः विद्या विद्यालयः विद्यालयस्य विद्यालयस्य विद्यालय वृक्षः वृक्षस्य बालकः वृक्षस्य हम्म, बालकस्य बालकस्य इतोपि कः दूरभाषः दूरभाषस्य दूरभाषस्य रावणस्य विभीषणः विभीषणस्य विभीषणस्य अंगदः अंगदस्य अंगदस्य नकुलः नकुलस्य सहदेवः नकुलस्य सहदेवस्य सहदेवस्य हा अर्जुनः अर्जुनस्य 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 युधिष्ठिरः युधिष्ठिरस्य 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 संतोष दादा तुम्हाला थोडं उशिरा ऐकायला येते बरं का, म्हणजे नॅचरल लाईक ह्याच्यामुळे नेटवर्क इश्यू. ठीक आहे, बघा एकदा. सीता सीतायाः सीता सीतायाः सीता सीतायाः लता लतायाः गीता लतायाः गीता गीतयाः गीतायाः गीतायाः नीता नीतायाः लता लतायाः नीतायाः पाठशाला पाठशालायाः पाठशालया शालायाः नौकयाः नाही. नौकयाः नौकायाः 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 बालिका बालिकायाः बालिकायाः सीता सीतायाः एकः अस्ति पुल्लिङ्गः एकः अस्ति पुल्लिङ्गम् एकमस्ति स्त्रीलिङ्गम्. अस्तु. सीता देवकी अपि स्त्रीलिङ्गं भवति. देवकी देवक्याः कथमस्ति? देवकी देवक्याः गौरी गौर्याः देवी देव्याः देव्याः दैव्याः दैव्याः एतावत् देवकी. जननी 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 जनन्याः जनन्याः पुत्री पुत्र्याः पुत्र्याः. अस्तु. अभिनेत्री अभिनेत्र्याः अस्तु. अभिनेत्र्याः रामस्य सीता सीतायाः देवकी देवक्याः. एकवारम् आवर्तनं करोमि. रामः रामस्य कृष्णः कृष्णस्य सीता सीतायाः पाठशालायाः. यदा अहं वदामि तदा शृण्वन्तु. यदा अहं पृच्छामि वदन्तु इति तदा एव वदन्तु. यदा अहं वदामि यदा अहं पाठयामि ध्यानेन शृण्वन्तु.
यदि भवन्तः भवत्यः जानन्ति तर्हि अपि। सीता श्रवणेन अग्रे गन्तव्यः। सीता सीतायाः, पाठशालायाः, देवकी देवक्याः, देवकी देवक्याः, देवी देव्याः, गौरी गौर्याः एतावत्। जननी जनन्याः अग्रे गच्छामः। पश्यतु, राम दशरथः रामः, शिवः गणेशः, पाण्डुराजः अर्जुनः, वसुदेवः कृष्णः, बिन्दुसारः अशोकः, रावणः अक्षयः। सम्यक्। वामभागे सम्यक्। पितॄणां नामानि, दक्षिणभागे पुत्राणां नामानि। वामतः दक्षिणतः पश्यामः यदि समयः अस्ति तर्हि, अन्यथा श्वः परश्वः प्रपरश्वः पश्यामः द्रक्ष्यामः। वामभागे दशरथः, दक्षिणभागे पुत्राः, वामभागे पितरः, पिता पितरौ पितरः। अस्तु, दशरथः। पश्यतु कथं वाक्यानि वदनीयानि। आदौ अहं वदामि, अनन्तरं भवन्तः सर्वे एकम् एकं वाक्यं वदन्तु। स्वस्य विषये अपि वदति तर्हि अपि सम्यक्। पश्यतु, दशरथः। दशरथस्य पुत्रः रामः। शृण्वन्तु, म्यूट् कुर्वन्तु, तूष्णीं भवन्तु। दशरथस्य पुत्रः रामः, शिवस्य पुत्रः गणेशः, पाण्डुराजस्य पुत्रः अर्जुनः, वसुदेवः वसुदेवस्य पुत्रः कृष्णः, क्षम्यताम्, वसुदेवस्य पुत्रः कृष्णः, हाँ, बिन्दुसारस्य पुत्रः अशोकः, रावणस्य पुत्रः अक्षयः। सम्यक्। एकवारं शीघ्रं वदामि, अनन्तरं वदन्तु। दशरथः दशरथस्य, शिवः शिवस्य, पाण्डुराजः पाण्डुराजस्य, वसुदेवः वसुदेवस्य, बिन्दुसारः बिन्दुसारस्य, रावणः रावणस्य, दिनकरस्य पुत्रः वसन्तः। स्वस्य विषये अपि अनन्तरं वदन्तु। इदानीं यत् पटे दृश्यते, स्क्रीन् मध्ये दृश्यते, तदेव वदन्तु। एकमेकं वाक्यम्, एकमेकं छात्रः, एका छात्रा वदन्तु। अंजलि भगिनी, आं महोदय। धनश्री भगिनी, मंगल भगिनी, किरण भगिनी, अनन्तरं सन्तोष महोदय। पश्यन्तु इदानीं। हाँ, एकमेकं वाक्यं। दशरथस्य पुत्रः रामः। दशरथस्य पुत्रः रामः। अग्रे। शिवस्य पुत्रः गणेशः। गणेशः। अस्ति वयं मनसि एव वदामः। दशरथस्य पुत्रः रामः अस्ति। किमर्थं वदामि? क्रियापदेन विना, क्रियापदं विना वाक्यं न भवति। एषः संस्कृतस्य दण्डः, नियमः। किं? क्रियापदेन विना वाक्यं न भवति। अतः मनसि क्रियापदं योजनीयम्। क्रियापदः योजनीयः। अवगतं किम् उक्तवान्? अवगतम्। वाक्यामध्ये क्रियापद नसेल तर त्याला वाक्य म्हणत नाहीत, म्हणून क्रियापद आपल्याला लावायचे. आपण म्हणत नाही, पण डोक्यात ठेवायचे आहे.
अग्रे मंगल भगिनी. हा, आम् पाण्डुराजस्य पुत्रः अर्जुनः उत्तम. किरण भगिनी. वसुदेवस्य पुत्रः कृष्णः अस्ति. आम, महोदय, संतोष महोदय. हा, त्यांना उशिरा आवाज जातोय. बीणा भगिनी. रावणस्य पुत्रः अक्षयः. रावणस्य पुत्रः अक्षयः. बिन्दुसारः. बिन्दुसारस्य पुत्र अशोकः. बिन्दुसारस्य पुत्रः अशोकः. लेट् पन्थेट्. अस्तु. इदानीं पिता. पश्यन्तु, उत्तमम्. एतत् सर्वम् उत्तमम् अस्ति. अस्माभिः एतत् पठित्वा व्यवहारे वदनीयानि वाक्यानि. अत्र एतत् पठन्तु, व्यवहारे भिन्नानि वाक्यानि रचयन्तु, वदन्तु च. अस्तु, एकवारं वदामि, सर्वं न वदामि. किमर्थं? सर्वे बुद्धिमन्तः बुद्धिमत्तयः अत्र सन्ति. अतः रामः रामस्य पिता दशरथः. अक्षयस्य पिता रावणः. हा, वदतु अंजलि भगिनी. गणेशस्य पिता शिवः. शिवः. धनश्री भगिनी. अर्जुनस्य पिता पाण्डुराजः. मंगल भगिनी. अशोकस्य पिता कृष्ण. कृष्णस्य पिता किमस्ति? वसुदेवः. हा, किरण महोदय. अशोकस्य पिता बिन्दुसारः. बीना भगिनी. अक्षयस्य पिता रावणः अस्ति. महोदय, किमपि वदतु. कस्य पिता? हा, एकं वाक्यं वदतु. काय सांगू सर? अस्तु. काय सांगू? दशरथः कस्य पिता? दशरथ. हॅलो, तुम्ही एकदा नेटवर्क चेक करा. असं चालणार नाही. तुमचे रिप्लाय लेट येतात. असं नाही चालणार. चेक करा एकदा. आता आवाज येतो? आवाज आम्हाला पहिला पण येतोय, पण तो वेळेत आला पाहिजे ना. अच्छा, हा, आता बरोबर आला. ओके. हा, लक्ष द्या. अस्तु. अहम् इदानीं प्रश्नान् पृच्छामि. अशोकः कस्य पुत्रः? वदन्तु. कापि. अशोकस्य पुत्रः प्रश्नं शृणोतु. अशोकः कस्य पुत्रः? बिन्दुसारः पुत्रः. बिन्दुसारस्य पुत्रः. अस्तु. उत्तमम्. हा, रावणः कस्य पिता? रावणः अक्षयस्य पिताः. नाही, पिता. आहे बरोबर. स्क्रीनवरती बघा. पिता. पिता. कारण की पिता पुल्लिंग शब्दः अस्ति. विसर्ग नास्ति, तर्हि अपि पुल्लिंग शब्दः अस्ति. अस्तु. पाण्डुराजः कस्य पिता? कोऽपि वदतु. पाण्डुराजः अर्जुनस्य पिता. हा, संतोष दादा, 1-2 वाक्य सांगितल्यानंतर बाकीच्यांना सांगू द्या. ठीक आहे? सॉरी. हा, 1-2 तुम्ही सांगा, पण प्रत्येक नाही. अस्तु. अन्तिमः प्रश्नः.
कृष्णः कस्य पुत्रः? कृष्णः वसुदेवस्य पुत्रः। हा भवान् भवती कस्य कस्य पुत्रः अस्ति वदन्तु। एतत् सम्यक् नास्ति, पितुः नाम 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 पृच्छामि, किन्तु अभ्यासार्थे एव पृच्छामि, न कोऽपि अन्यः हेतुः। कस्य कस्य पुत्रः, कस्य कस्य पुत्री वदतु। वासुदेवस्य पुत्री अंजलि। वासुदेवस्य पुत्री अंजलि। हाँ, दिनकरस्य पुत्रः वसन्तः। वदन्तु कस्य पुत्री? नामदेवस्य पुत्री मङ्गला। नामदेवस्य पुत्री मङ्गला। प्रभाकरस्य पुत्री धनश्री। प्रभाकरस्य पुत्री धनश्री। उत्तमम्। उत्तमस्य पुत्रः सन्तोषः। कस्य पुत्रः? उत्तमस्य पुत्रः सन्तोषः। उत्तमस्य पुत्रः सन्तोषः। आम्। हाँ, वीणा भगिनी, किरण भगिनी। हनुमन्तस्य पुत्री बीना। किरण हनुमन्तस्य पुत्री किरण। हाँ, संस्कृत मध्ये हनुमन्तः इति न वदामः। हनुमन्तः मराठी उच्चारः अस्ति। संस्कृत मध्ये हनुमान् शब्दः अस्ति, तद् भिन्नं चलति। हनुमतः पुत्री किरण। अस्तु, वीणा भगिनी। सुखदेवस्य पुत्री बीना। सुखदेव। हाँ सर। आम् आम् आम्। क्षम्यतां, भवत्यः पितुः नाम पृष्टवान्, किन्तु सरावार्तम्। अस्तु, अग्रे गच्छामः। पश्यतु, परशुरामः कर्णः, द्रोणाचार्यः एकलव्यः, रामकृष्णः विवेकानन्दः, वसिष्ठः रामः, बलरामः दुर्योधनः, आदिशङ्करः पद्मपादः। उत्तमम् उत्तमम्। अस्माकं ज्ञानवर्धनम् अपि अत्र भवति। वयं न जानीमः कः कस्य शिष्यः अस्ति। अत्र पश्यामः, अवगच्छामः अपि। अस्तु, परशुरामः, द्रोणाचार्यः, रामकृष्णः, वसिष्ठः, बलरामः, आदिशङ्करः, कर्णः, एकलव्यः, विवेकानन्दः, रामः, दुर्योधनः, पद्मपादः। शिष्यः वदामि, एकमेकं वाक्यं सर्वे वदन्तु। एकम् अहं वदामि। परशुरामः, शिष्यः कर्णः। परशुरामः परशुरामस्य शिष्यः कर्णः अस्ति। वदन्तु एकमेकं वाक्यम्। इदानीं सन्तोष महोदयतः अंजलि महोदया पर्यन्तं गच्छामः। सन्तोष महोदय वदतु। द्रोणाचार्यस्य शिष्यः एकलव्यः। द्रोणाचार्यस्य शिष्यः एकलव्यः। बीना भगिनी। रामकृष्णस्य शिष्य विवेकानन्दः। शिष्यः विसर्गं वदतु। हाँ, किरण भगिनी। वसिष्ठस्य शिष्यः रामः। शिष्यः अपि पुत्रवत् एव अस्ति, शिष्या अपि पुत्रीवत् अस्ति। अस्तु, बलरामः। मंगल भगिनी। बलरामस्य शिष्यः दुर्योधनः अस्ति। आदिशङ्करः। धनश्री भगिनी। आदिशङ्करस्य शिष्यः पद्मपादः अस्ति। अंजलि महोदया, किमपि वाक्यं वदन्तु यत्र गुरुः शिष्यः तेषां सम्बन्धः
अस्ति तादृशं वाक्यं परन्तु मह्यं न स्वीकरोतु मां न स्वीकरोतु अस्तु हा अग्रे वदन्तु शीघ्रं कस्य कः शिष्यः कस्य द्रोणाचार्यस्य शिष्यः अर्जुनः द्रोणाचार्यस्य शिष्यः अर्जुनः उत्तमम् उत्तमं कापि शङ्का नास्ति अत्र अस्तु अग्रे गच्छामः इदानीं विपरीतं पश्यामः एकं वाक्यम् अहं वद सर्वाणि वाक्यानि भवन्तः भवत्यः एव वदन्तु इदानीं अंजलि भगिनी कर्णः कर्णस्य गुरुः परशुरामः कर्णस्य गुरुः परशुरामः धनश्री भगिनी एकलव्यस्य गुरुः द्रोणाचार्यः मंगल भगिनी विवेकानंद विवेकानन्दस्य गुरुः रामकृष्णः हा अत्र मानसी भगिनी अपि अस्ति खलु आसीत् अस्ति आसीत् आसीत् अस्तु सा सिंगापुरतः अस्ति विवेकानन्दस्य गुरुः रामकृष्णः अग्रे किरण भगिनी रामस्य वसिष्ठः अस्ति आम् सर अहम् अपि अस्मि का मानसी अस्ति अस्तु वदतु दुर्योधनः गुरुः बलराम कथं वदिष्यति दुर्योधनस्य गुरुः हम्म बलरामः दुर्योधनस्य गुरुः बलरामः अस्ति अस्तु अग्रे बीना भगिनी पद्मपादस्य गुरुः आदिशङ्करः पद्मपादस्य गुरुः आदिशङ्करः अस्ति अस्तु नामदेवस्य गुरुः कः अस्ति नामदेवस्य गुरुः नामदेव ज्ञानदेवस्य न नामदेवस्य नाम नामदेवस्य अस्तु अतः शङ्का वर्तते अतः वक्तुं न शक्नुवन्ति अस्तु ज्ञानेश्वरस्य गुरुः कः अस्ति ज्ञानदेवस्य गुरुः मुखे भाऊ हा तस्य नाम वदन्तु निवृत्ति महाराज निवृत्तिः वा निवृत्तिनाथः ज्ञानदेवस्य गुरुः निवृत्तिनाथः अस्ति निवृत्तिनाथः अस्ति कृष्णस्य गुरुः सान्दीपनिः ऋषि सान्दीपनिः अस्ति वदन्तु वदन्तु गुरुः शिष्यः कः कस्य गुरु कः कस्य शिष्यः समर्थ रामदासः आता हे मोठी माणसं सगळे ह्यांची नावं घेताना बहुवचनात घ्यायला पाहिजे पण आपण सरावार अभ्यासार्थी एकवचने स्वीकुर्मः हा रामदास स्वामिनः किंवा रामदासस्य क्षम्यतां रामदासस्य शिष्यः शिवराजः अस्ति शिवराजः अस्ति उत्तमं शिवराजस्य गुरुः रामदासः अस्ति इतोपि गुरुशिष्यः प्रसिद्धः गुरुशिष्यः प्रसिद्धा गुरुशिष्या शिवाजीस्य गुरु दादोजी कोंडे शिवाजी महाराजस्य उत शिवराजस्य गुरुः दादोजी कोंडदेवः अस्ति तस्य कथा अस्ति एकस्मिन् दिवसे वदिष्यामि उत्तमा कथा आञ्जनेयस्य ईश्वरः आञ्जनेयस्य
गुरुः कथं वदामि? आञ्जनेयस्य ईश्वरः कः अस्ति? आञ्जनेयस्य ईश्वरः श्रीरामः अस्ति। श्रीरामस्य परमभक्तः कः अस्ति? श्री श्रीरामस्य परमभक्तः हनुमानस्य अस्ति। हनुमान अस्ति, आंजनेयः अस्ति. आञ्जनेयः। एकाने एक उत्तर जास्तीत जास्त 2 वेळा द्यायचे. हा? लक्षात ठेवा, म्हणजे सगळ्यांना संधी भेटेल. अस्तु, किं वदामि? हा, अस्तु, एतदेव. अग्रे गच्छामः. कोऽपि किमपि वक्तुमिच्छति, कापि किमपि वक्तुमिच्छति चेत् वदन्तु. कस्य गुरुः कः, कस्य शिष्यः कः? प्रसिद्धः व्यक्तिः, महापुरुषः. अस्तु अस्तु, इदानीम् अग्रे गच्छामः. स्त्रीलिङ्गे प्रवेशामः. पश्यन्तु पश्यन्तु पश्यन्तु, वयं सर्वाः न जानीमः, अतः ध्यानेन पश्यन्तु. एतत् अस्माकम् इतिहासः. ये नामानि अत्र सन्ति ते अस्माकम् इतिहासे भवन्ति. अस्तु, दशरथः, शिव, कौसल्या. दक्षिणे भागे यानि नामानि सन्ति तानि नामानि पठामि. कौसल्या, उमा, कुन्ती, सुभद्रा, अरुन्धती, मन्दोदरी. दशरथः, शिवः, पाण्डुराजः, एतत् सर्वं समानम् एव. अग्रे गच्छामः. पत्नी. वदन्तु वाक्यानि. दशरथस्य पत्नी. वदन्तु शीघ्रं शीघ्रं. हा, दशरथस्य पत्नी कौसल्या अस्ति. दशरथस्य पत्नी कौशल्या. अंजलि भगिनी. शिवस्य पत्नी उमा अस्ति. अस्तु, धनश्री भगिनी. पाण्डुराजस्य पत्नी कुन्ती. कुन्ती अस्ति. मंगल भगिनी. वसिष्ठस्य अर्जुन पत्नी अर्जुन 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 अर्जुनस्य पत्नी सुभद्रा अस्ति. उत्तमं. वसिष्ठ, मानसी भगिनी. मानसी उपस्थिता अस्ति वा? उपस्थिता अस्ति, किन्तु तस्य बीना भगिनी. वसिष्ठ. वसिष्ठस्य पत्नी अरुन्धती अस्ति. असति नाही, अस्ति. अस्ति. असति शब्दस्य भिन्नः अर्थः भवति. असति. अस्तु, सन्तोषः. रावणस्य पत्नी मन्दोदरी अस्ति. रावणस्य पत्नी मन्दोदरी अस्ति. मन्दोदरी, यस्य उदरम् अस्तु. कौसल्या. अस्तु, इदानीं पश्यन्तु. सीता, सीतायाः. नदी, नद्याः. स्मरन्तु स्मरन्तु सर्वे सर्वे स्मरन्तु. सीता, सीतायाः. नदी, नद्याः. वदन्तु इदानीं. अंजलि भगिनी. कौसल्याः न पती. न हा, अन्ये पूर्णे भवन्ति. कौसल्यायाः कौसल्याया. न अंजलि भगिनी एव वदिष्यति. हा, सीता, सीतायाः. कौसल्या, कौसल्याः. न. सीता, सीतायाः. कौसल्या, कौसल्याः. न न. न. सीता, सीतायाः. जया, जयायाः. कौसल्या, कौसल्या, कौसल्यायाः.
कौसल्यायाः वदन्तु पती पतिः दशरथः पतिः पतिः दशरथः धनश्री भगिनी उमायाः पतिः शिवः शिवः मंगल भगिनी कुन्त्याः पतिः कुन्त्याः नदी कुन्त्या नद्याः कुन्ती कुन्त्या कुन्त्याः नदी नद्याः कुन्ती कुन्त्याः कुन्त्याः पतिः कुन्त्याः पतिः अर्जुनः सॉरी पाण्डुराजः क्षम्यताम् अस्तु बीना भगिनी सुभद्रा सुभद्रा सुभद्रायाः पतिः पतिः अर्जुनः उत्तमं मानसी भगिनी अरुन्धती अस्तु कः अस्ति किरण भगिनी अरुन्धती अरुन्धत्या हा नदी नद्याः अरुन्धती अरुन्धत्याः पतिः वसिष्ठः अस्ति वसिष्ठः अस्ति संतोष महोदय मंदोदरी ह्या बरोबर ना नदी नद्याः नद्याः मंदोदरी याः मंदोदर्याः सॉरी मंदोदर्याः मंदोदर्याः दर्या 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 मंदोदर्याः पतिः रावणः रावणः अस्ति सम्यक् एकवारं वदामि अत्र काठिन्यं भवति किमर्थं स्त्रीलिङ्ग अस्ति अतः काठिन्यम् अस्तु कौसल्यायाः उमायाः अरे देवा कुन्ती कुन्त्याः सुभद्रायाः अरुन्धती अरुन्धत्याः मंदोदरी मंदोदर्याः कौसल्यायाः एकनिमिषम् उमायाः कुन्त्याः सुभद्रायाः अरुन्धत्याः मंदोदरी पृच्छतु भगिनी अंजल्याः पुत्रः चिन्मयः सम्यक् एव पतिः पतिना नाम न पृच्छामि अस्माकं संस्कृतौ तस्य नाम न स्वीकुर्वन्ति अस्तु इदानीं संस्कृतिः नास्ति पतिः अपि पतिः नास्ति अतः सर्वं प्रचलति एवमेव अस्तु एकवारं पश्यतु रामः अन्तिमः आवर्तनम् अन्तिमः पाठः अन्तिमः विषयः रामः रामस्य कः वदति वदन्तु एकमेकं रामस्य पत्नी कौशल्याः रामस्य पत्नी कौशल्या बाबा सीता सॉरी चुकून आलं असू द्या सीता कशाला सीता सीता परत बोला एकदा रामस्य पत्नी सीता अस्ति वीणा भगिनी बोला रामस्य भ्राता सर नाव नाही मला माहिती लक्ष्मण पूर्णं वाक्यं वदतु रामस्य भ्राता लक्ष्मणः
लक्ष्मण इति मराठी भाषायां लक्ष्मणः अस्तु मंगल किरण भगिनी रामस्य भक्तः हनुमान् अस्ति। हनुमानः न हनुमान शब्दः भिन्नं चलति। हनुमान हनुमन्तौ हनुमन्तः न तु रामवत्। शिष्य भक्तः ईश्वरवत् न चलति, भक्तः ईश्वरात् अग्रे अस्ति। अस्तु कः वदति मंगल भगिनी? शीघ्रं। शत्रुघ्न कुत्र अस्ति अत्र? क्या शत्रुः किं वदामि? अहं वदामि। न, वदतु। सा एव वदिष्यति। रामस्य वदतु। शत्रुः। उत्तमं, सम्यक्। रामस्य पश्यतु अत्र, रामस्य पत्नी सीता, रामस्य भ्राता लक्ष्मणः, रामस्य भक्त हनुमान्। अत्र किं भविष्यति? इदानीं धनश्री भगिनी वदतु। रामस्य शत्रुः रावणः। रामस्य शत्रु रावणः। अंजलि भगिनी। रामस्य अम्बा कौशल्या। रामस्य अम्बा, रामस्य माता कौशल्या। कः वदिष्यति? मंगल भगिनी वदतु इदानीं। न? अस्तु, कः वदिष्यति? रामस्य पिता दशरथः। रामस्य पिता दशरथः। एकवारं पश्यतु। रामः, रामस्य पत्नी सीता, रामस्य भ्राता लक्ष्मणः, रामस्य भक्तः आञ्जनेयः, रामस्य शत्रुः रावणः, रामस्य अम्बा कौसल्या, रामस्य पिता दशरथः। अहमपि अस्माकं पत्नी भ्राता भक्तः नास्ति, शत्रुः अपि नास्ति। अहं न मन्ये कमपि शत्रुः, किन्तु यदि मां शत्रुवत् पश्यन्ति चेत् अहमपि सर्वे वदामि। न, इदानीं नास्ति आवश्यकता। अम्बा, रामस्य अम्बा। अस्तु, सर्वं स्वस्य विषये सर्वं वदन्तु, न अत्र जानन्तु। अस्तु, एकं गीतं गायामः। षष्ठी विभक्ति गीतम्, उत्तमं गीतं, समीचीनं गीतं, बहु आनन्ददायी गीतम्। अस्तु, पश्यतु। एषः मृदुलमुकुन्दः। एषः मृदुलमुकुन्दः। मृदुल इत्युक्ते सॉफ्ट, कोमल, मृदु। अहं वदामि, एकमेकं छात्रः, एकः छात्रः, एका छात्रा मम पश्चात् अनुगायन्तु। अस्तु, क्रमः अस्ति अंजलि, धनश्री, मंगल, बीना, किरण, संतोष। एकवारं वदामि, अंजलि एतत् क्रमं समाप्तिपर्यन्तं भविष्यति। अंजलि, धनश्री, मंगल, बीना, किरण, संतोष। विपरीत उलट पण जाऊ शकतो आपण, कधी कधी उलट, कधी कधी सुलट। अस्तु, अंजलि भगिनी, एकमेकं वाक्यं सर्वे वदिष्यन्ति। मृदुलमुकुन्दः मृदुलमुकुन्दः काचिं गच्छति
गच्छति संस्कृत भारती मध्ये एतद् गीतं बहु सम्यक् पाठयति। मृदुल मुकुन्दः काशीं गच्छति। मृदुलमुकुन्दः काशीं गच्छति। आरम्भः कथं भवति? मृदुल मुकुन्दः काशीं गच्छति। अस्तु, अग्रे मृदुलमुकुन्दः काशीं गच्छति। पश्यतु, का अस्ति सा? अम्बा। मृदुल मुकुन्दः मुकुन्दस्य अम्बा। मृदुल मुकुन्दः मुकुन्दस्य अम्बा काशीं मृदुल गच्छति। मृदुल मुकुन्दः मुकुन्दस्य अम्बा काशीं गच्छति। मृदुल मुकुन्दः मुकुन्दस्य अम्बा काशीं गच्छति। अग्रे मंगल भगिनी, वृद्धा माता पश्यतु। मृदुल मुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी। वदन्तु मंगल भगिनी। मृदुलमुकुन्दः काशीं गच्छति। काशीं गच्छति, अन्ते आगमिष्यति इदानीं। देव अहं यत् वदामि तत् ध्यानेन शृण्वन्तु। मृदुल मुकुन्दः मुकुन्दस्य अम्बा। मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी काशीं गच्छति। अस्तु, पश्यतु, अग्रे वीणा भगिनी। मृदुल मुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री। वदतु। मृदुल मुकुन्दः मुकुन्दस्य अम्बा अम्बाया जननी जनन्याः पुत्री। लक्ष द्या। अम्बायाः जननी जनन्याः पुत्री। अम्बायाः जननी जनन्याः पुत्री। काशीं गच्छति। काशीं गच्छति। रिपीट करण्यामध्येच मजा आहे। मृदुल मुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री काशीं गच्छति। मृदुल मुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री काशीं गच्छति। पश्यतु, पश्यन्तु। मुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः, षष्ठी विभक्ति। अस्तु, पश्यतु, अत्र मुकुन्दस्य पुत्र्याः मित्रम्। अस्तु, मृदुल अग्रे कः अस्ति? किरण भगिनी। मृदुल मुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रम्। मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं काशीं गच्छति। ठीक है। मृदुल मुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं काशीं गच्छति। पश्यतु, मित्रस्य शुनकः, शुनकः श्वानः। कः अस्ति अग्रे? सन्तोष महोदय। मृदुल मुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः। बोला।
मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बाया जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः काशीं गच्छति काशीं गच्छति मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः काशीं गच्छति वदतु बोलो हा गायामि गायानि गायतु मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बाया जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः काशीं गच्छति इदानीं विनोदार्थे मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः शुनकस्य पुच्छं काशीं गच्छति मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः शुनकस्य केशाः काशीं गच्छति एतद् विनोदार्थी कः वदिष्यति पूर्णम् मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः शुनकस्य केशाः काशीं गच्छति कः वदिष्यति पूर्णम् मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः शुनकस्य केशं काशीं गच्छति शुनकस्य केशाः केशाः शुनकस्य केशाः काशीं गच्छति मम गुरुः वदति स्म केशस्य गन्धः काशीं गच्छति गन्धः अपि काशीं गच्छति अस्तु तर हा हे तुम्ही म्हणायचो होतं आमचं इतोपि कः पिकनिक हा. सॉन्ग होतं आमचं आम्ही म्हणायचो इतोपि कः वदिष्यति मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः शुनकस्य पुच्छं पुच्छस्य केशः केशस्य गन्धः काशीं गच्छति एक जण अजून कोणीतरी नवीन पैकी ज्यांना हे माहिती नाही पण पहिल्यांदा ऐकल्यानं म्हणतायत ओपी कापी धनश्री भगिनी होऊन जाऊ द्या मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः शुनकस्य केशः काशीं गच्छति उत्तमं किरण भगिनी इदानीं भोजनं पचामि इदानीं भोजनं पचति अस्तु अस्तु संतोषः गायतु तर मला बघावं लागेल तसं मला बोलता नाही येणार येणार बोला मदत करतो सहाय्यं करोमि करिष्यामि गायतु हा ओके मृदुल मुकुंदम इथून हा. नाही सुरुवात करू शकत हा मग तेच येतं ना. मध्ये हा इदानीं किं सर्वं समक्षमेव अस्ति अस्तु मृदुलमुकुन्दः मुकुन्दस्य अम्बा अम्बायाः जननी जनन्याः पुत्री पुत्र्याः मित्रं मित्रस्य शुनकः शुनकस्य केशः
केशानां गन्धः काशीं गच्छति। अस्तु कः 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 का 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 कः वदिष्यति? गीताश्लोकं कः गातुमिच्छति? गीताश्लोकं कः कः गातुमिच्छति? तत्र इच्छुकाः तेषां स्वागतं। हा, कः गातुमिच्छति? अहं गायामि। गायतु। अन्तःकाले च मामेव अन्तःकाले च मामेव स्मरन् मुक्त्वा कलेवरम् स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावम् यः प्रयाति समद्भावम् याति नास्त्यत्र संशयः। याति नास्तत्र संशयः याति नास्त्यत्र संशयः। याति नास्त्यत्र संशयः। उत्तमम्। अहं वदामि पूर्णं श्लोकं, तस्य अर्थं निमिषद्वयात् वदामि। अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावम् याति नास्त्यत्र संशयः। भगवान् कृष्णः गीतायाः 8मे अध्याये जीवने यथार्थः विजयः कः अस्ति, किम् अस्ति इति वदति। म्यूट करा सर्वांनी, महत्त्वाचा विषय। कृष्णः गीतायाः 8मे अध्याये जीवने सत्यविजयः कः अस्ति वदति। सत्य यशः कः अस्ति इति वदति। जीवनस्य उद्देश्यम् एकस्मिन् श्लोके एव वदति। किमर्थं वयं जीवामः? अन्तकाले यदा वयम् इदं शरीरं त्यक्तुं सज्जाः भवन्ति, तस्मिन् काले, अन्तकाले यत्र श्वासः एव भवति, उच्छ्वासं न भवति, तदा यदा इदं शरीरं त्यक्तुं सज्जाः भवन्ति, तदा तस्मिन् कालः अन्तकालः। तस्मिन् काले अंतःकाले जेव्हा आपण शरीर सोडणार तेव्हा, अंतकाले च शब्देन बृहत् भेदः निर्मितवान्। च इत्युक्ते अंतःकाले जीवने अपि। च म्हणजे काय? आणि अंतकाले शेवटच्या काळी, च जीवने म्हणजे जीवन जगत असताना, आणि शेवटी. काही लोक याचा चुकीचा अर्थ घेतात. काय अर्थ घेतात? देवाने सांगितले शेवटीच नाव घ्यायचे, मग देव आयुष्यभर कशाला घ्यायचंय? आयुष्यभर केलंय तेच शेवटी चित्र पुढे चालू असतं. म्हणून अतः अंतःकाले यदा गमन समयः आगच्छति, तस्मिन् समये तस्मिन् काले मां स्मरन्, माम ईश्वरं स्मरन्, ध्यायन्, चिन्तयन्, ध्यात्वा चिन्तयित्वा कलेवरं मुक्त्वा, यः कलेवरं शरीरं त्यजति सः मोक्षं प्रति गच्छति। अत्र संशयः न। यः अंतःकाले ईश्वरं स्मरति सः मोक्षं प्रति गच्छति, तस्य जीवनं
सफलं भवति तस्य सर्वं कार्यं समाप्तं भवति। कस्य यः अंतःकाले जीवने च ईश्वरं स्मरति तस्य, यः प्रयाति यः गमनं करोति ईश्वरं स्मृत्वा स मद्भावं याति सः मां प्राप्नोति सः मत्स्वरूपं भवति अत्र संशयः नास्ति। उत्तमः श्लोकः। अस्माकं जीवनस्य साफल्यं यदि कुत्र वर्तते तर्हि एतस्मिन् श्लोके एव वर्तते। किमस्ति तत्? मरणसमये गमनसमये ईश्वरस्य स्मरणं भवेत्, तदेव अस्माकं साफल्यं, तत्र एव अस्माकं जीवनं पूर्णम् अभवत्। यदि मरणसमये धनं स्मरामि, पत्नीं स्मरामि, पुत्रं स्मरामि, गृहं स्मरामि, तर्हि पुनः एकवारम् अस्मिन् जगति अस्मिन् विश्वे आवर्तनम् अवश्यम् एव भविष्यति। अतः भगवान् वदति सत्ययशः किमस्ति? सत्ययशः मरणकाले गमनसमये ईश्वरस्य स्मरणम् एव सत्य साफल्यं वर्तते। अत्र विरमामः, श्वः मेलिष्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। धन्यवादः। शुभरात्रि। हरे कृष्ण। शुभरात्री।